नमो नमः। हलन्तपुल्लिङ्गे नवमे भागे पथिमथ्यरिभुक्षामात् पन्थाश्च मन्थाश्च रिभुक्षाश्च पथिमथ्यरिभुक्षाणः तेषामिति विग्रहः। सावण्डुहः इत्यतः सौ इत्यनुवर्तते। आदिति तपरकरणम्। आकार एव विधेयः तेन सूत्रार्थो लभ्यते। पथिमथ्यरिभुक्षाम् आकारो अन्तादेशः स्यात् सौ परे। इतोत्सर्वनामस्थाने पथिमथ्यरिभुक्षाम इत्यनुवर्तते इति तपरकरणं स्पष्टार्थम्। पथ्यादिषु त्रिषु दीर्घप्लुतयोरसम्भवात् तेन सूत्रार्थो भवति। पथ्यादेरिकारस्य अकारः स्यात् सर्वनामस्थाने परे। थोन्थः। थोन्थः इति छेदः, थः इति स्थानषष्ठिः। आदेशे अकार उच्चारणार्थः पथि मथि ग्रहणम् अनुवर्तते। इतोत्सर्वनामस्थाने इत्यतः सर्वनामस्थाने इति अनुवर्तते। तेन सूत्रार्थो लभ्यते। पथिमथोस्थस्य नथादेशः स्यात् सर्वनामस्थाने परे, यथा पन्थाः, पन्थानौ, पन्थानः, पन्थानम् इत्यादि। पन्थाः पन्थानौ पथिन् शब्दात् अर्थवद्धातुरप्रत्ययः प्रातिपदिकम् इति सूत्रेण प्रातिपदिकसंज्ञायां प्रथमैकवचने सुविभक्तौ अनुबन्धलोपे पथिमथ्यरिभुक्षामात् इति सूत्रेण नकारस्य स्थाने आकारो अन्तादेशे पथि आ स इति जाते। इतोत्सर्वनामस्थाने इति सूत्रेण इकारस्य स्थाने अकारादेशे कृते। पथ आ स इति जाते। थोन्थः इति सूत्रेण नथादेशे कृते। अकः सवर्णे दीर्घः इति सूत्रेण सवर्णदीर्घे कृते। सस्य ऋत्वे विसर्गे पन्थाः इति रूपं सिद्धम्। पन्थानौ इत्यत्र प्रातिपदिके प्रथमा द्विवचने और्भक्तौ अत्वे नथादेशे पन्थानौ इति रूपं सिद्धम्। भस्यटेर्लोपः पथिमथ्यरिभुक्षाम् इत्यनुवर्तते। तेन सूत्रार्थो लभ्यते। भसंज्ञकस्य पथ्यादेष्टेर्लोपः स्यात्, यथा पथः, पथा इत्यादि। एवमेव पथिन् रिभुक्षिन् इत्यनयोः रूपाणि। पथः, पथा, पथिभ्याम्। पथिन् शब्दात् प्रातिपदिकसंज्ञायां द्वितीया बहुवचने षष्विभक्तौ अनुबन्धलोपे पथिन् अस् इति जाते। यचिभम् इति सूत्रेण भसंज्ञायां भस्यटेर्लोपः इति सूत्रेण टेः अर्थात् पथिन् इत्यस्य इन भागस्य लोपे कृते पथस् इति जाते। सस्य ऋत्वे विसर्गे पथः इति रूपं सिद्धम्। पथा इत्यत्र पथिन् शब्दात् प्रातिपदिकात् तृतीयैकवचने टाविभक्तौ अनुबन्धलोपे भस्यटेर्लोपः इति सूत्रेण टिलोपे पथा इति रूपं सिद्धम्। पथिभ्याम् इत्यत्र तृतीया द्विवचने भ्यां विभक्तौ
पदसंज्ञायां न लोपः प्रातिपदिकान्तस्य इति सूत्रेण नकारस्य लोपे कृते पथिभ्याम् इति रूपं सिद्धम्। श्नान्ताषट् शश्च नश्च श्नौ ष्टुत्वेन अणः श्नौ अन्तौ यस्याः सा श्नान्ता बहुगणवतुडति संख्या इत्यतः संख्या इत्यनुवर्तते तेन सूत्रार्थो लभ्यते। शान्ता नान्ता च संख्या षट् संज्ञा स्यात्। यथा पंच पंच पंचभिः पंचभ्यः। पंचन शब्दात् अर्थवत् धातुरप्रत्ययः प्रातिपदिकम् इति सूत्रेण प्रातिपदिक संज्ञायां नित्यं बहुवचनान्तात् प्रथमा बहुवचने जसि अनुबन्धलोपे श्रान्ता षट् इति सूत्रेण जसः लोपे न लोपः प्रातिपदिकान्तस्य इति सूत्रेण न लोपे कृते पंच इति रूपं सिद्धम्। पंचभ्यः इत्यत्र पंचन शब्दात् प्रातिपदिक संज्ञायां तृतीया द्विवचने बहुवचने भ्यस् विभक्तौ पदसंज्ञायां न लोपे पंचभ्यः इति रूपं सिद्धम्। अत्र तृतीया द्विवचनस्य स्थाने तृतीया बहुवचने भ्यस् इति पठनीय। नोपधायाः न इति लुप्तषष्ठीकं भ्रलोपे पूर्वस्य दीर्घो न इत्यतः दीर्घ इत्यनुवर्तते नामि इत्यनुवर्तते तेन सूत्रार्थो लभ्यते। नान्तस्योपधाया दीर्घः स्यात् नामि परे पंचानां पंचसु। पंचानां पंचसु पंचन शब्दात् प्रातिपदिकात् षष्ठ्यां बहुवचने आमे विभक्तौ पंचन आम इति जाते षट् चतुर्भ्यश्च इति सूत्रेण नुडागमे अनुबन्धलोपे पंचन नाम इति जाते न लोपः प्रातिपदिकान्तस्य इति सूत्रेण न लोपे कृते नामि इति सूत्रेण दीर्घे प्राप्ते न लोपः सुप्स्वर संज्ञात्वक विधिषु कृति इति सूत्रेण न लोपस्य सिद्धत्वात् दीर्घ निषेधे नोपधाया इति सूत्रेण उपधा दीर्घे पंचानाम इति रूपं सिद्धम्। पंचसु इत्यत्र पंचन शब्दात् प्रातिपदिक संज्ञायां सप्तमी बहुवचने सुब् विभक्तौ अनुबंध लोपे न लोपे पंचसु इति रूपं सिद्धम्। अष्टन आविभक्तौ रायो हलि इत्यतः हलि इत्यनुवर्तते तदादिविधौ सूत्रार्थो लभ्यते। अष्टन आत्वं स्यात् हलादौ विभक्तौ। अष्टाभ्यः औष् जश्शसोः षि इत्यतः जश्शसो इत्यनुवर्तते। अष्टाभ्यः पंचमी तस्मादित्युत्तरस्य इति निर्देशे अष्टा इत्याकारान्त शब्दो विवक्षितः तेन सूत्रार्थो लभ्यते। कृताकारादष्टनः परयोः जश्शसोः औष् स्यात् अष्टाभ्यः इति वक्तव्ये। कृतात्वनिर्देशो जश्शसोः विषये आत्वं ज्ञापयति अर्थात् अष्टभ्यः इत्यस्थाने अष्टाभ्य इति उक्तं तेन आत्वं भवति इति। उदाहरणानि अष्टौ अष्टौ
अष्टाभिः अष्टानाम् अष्टासु। अष्टौ अष्टौ अष्टन् शब्दात् नित्यं बहुवचनान्तात् कृत्तद्धितसमासाश्च इत्यनेन सूत्रेण प्रातिपदिकसंज्ञायां प्रथमा बहुवचने जसि अनुबन्धलोपे अष्टन् अस् इति जाते अष्टन आविभक्तौ इति सूत्रेण नकारस्य स्थाने आकारोन्तादेशे कृते अष्ट आ अस् इति जाते अकः सवर्णे दीर्घः इति सूत्रेण सवर्णदीर्घे कृते अष्टा अस् इति जाते अष्टाभ्य औष् इति सूत्रेण औषादेशे षित्वात् सर्वादेशे वृद्धिरेचि इति सूत्रेण वृद्धौ अष्टौ इति रूपं सिद्धम्। पुनः अष्टौ इत्यत्र द्वितीया बहुवचने षस् विभक्तौ पूर्ववद्रूपम् अष्टाभिः अष्टानाम् अष्टासु। अष्टन् शब्दात् प्रातिपदिकसंज्ञायां तृतीया बहुवचने भिसि विभक्तौ अष्टन आविभक्तौ इति सूत्रेण आकारोन्तादेशे कृते अकः सवर्णे दीर्घः इति सूत्रेण सवर्णदीर्घे कृते अष्टाभिस् इति जाते सस्य ऋत्वे विसर्गे अष्टाभिः इति रूपं सिद्धम्। अष्टानाम् इत्यत्र अष्टन् शब्दात् नित्यबहुवचनान्तात् षष्ठ्यां बहुवचने आमि विभक्तौ अष्टन् आविभक्तौ इति सूत्रेण आत्वे कृते षट्चतुर्भ्यश्च इति सूत्रेण नुडागमे अनुबन्धलोपे अकः सवर्णे दीर्घः इति सूत्रेण सवर्णदीर्घे कृते अष्टानाम् इति रूपं सिद्धम्। अष्टासु इत्यत्र प्रातिपदिकसंज्ञायां सप्तम्यां बहुवचने सुप् विभक्तौ अनुबन्धलोपे अष्टन आविभक्तौ इति सूत्रेण आत्वे अकः सवर्णे दीर्घः इति सूत्रेण सवर्णदीर्घे अष्टासु इति रूपं सिद्धम्। नमो नमः।